अथाष्टाचत्वारिंशः सर्गः। तेषामेवम् विषण्णानाम् पीडितानामतीव च बाष्पविप्लुतनेत्राणाम् सशोकानाम् मुमूर्षया अभिगम्य निवृत्तानाम् रामम् नगरवासिनाम् उद्गतानीव सत्त्वानि बभूवुरमनस्विनाम् स्वम् स्वम् निलयमागम्य पुत्रकारैः समावृताः अश्रूणि मुमुचुः सर्वे बाष्पेण पिहिताननाः न चाहृष्यन्न चामोदन् वणिजो न प्रसारयन् न चाशोभन्तपण्यानि नापचन् गृहमेधिनः नष्टम् दृष्ट्वा नाभ्यनन्दन् विपुलम् बाधनागमम् पुत्रम् प्रथमजम् लब्ध्वा जननीनाप्यनन्दता गृहे गृहे रुदत्यश्च भर्तारम् गृहमागतम् व्यगर्हयन्त दुःखार्ता वाग्भिस्तोत्रैरिव द्विपान् किम् नु तेषाम् गृहैः कार्यम् किम् दारैः किम् धनेन वा पुत्रैर्वापि सुखैर्वापि येन पश्यन्ति राघवम् एकः सत्पुरुषो लोके लक्ष्मणः सह सीतया योऽनुगच्छति काकुत्स्थम् रामम् परिचरन् वने आपगाः कृतपुण्यास्ताः पद्मिन्यश्च सरांसि च येषु यास्यति काकुत्स्थो विगाह्य सलिलम् शुचि शोभयिष्यन्ति काकुत्स्थमटव्यो रम्यकाननाः आपगाश्च महानूपाः सानुमन्तश्च पर्वताः काननम् वापि शैलम् वा यम् रामोऽनुगमिष्यति प्रियातिथिमिव प्राप्तम् नैनम् शक्ष्यन्त्यनर्चितुम् विचित्रकुसुमापीडा बहुमञ्जरिधारिणः राघवम् दर्शयिष्यन्ति नगाभ्रमरशालिनः अकाले चापि मुख्यानि पुष्पाणि च फलानि च दर्शयिष्यन्त्यनुक्रोशात् गिरयो राममागतम् प्रस्रविष्यन्ति तोयानि विमलानि महीधराः विदर्शयन्तो विविधान् भूयश्चित्रांश्च निर्झरान् पादपाः पर्वताग्रेषु रमयिष्यन्ति राघवम् यत्र रामो भयन्नात्र नास्ति तत्र पराभवः स हि शूरो महाबाहुः पुत्रो दशरथस्य च पुरा भवति नो दूरादनुगच्छाम राघवम् पादच्छाया सुखम् भर्तुस्तादृशस्य महात्मनः स हि नाथो जनस्यास्य सगतिः सपरायणम् वयम् परिचरिष्यामः सीताम् यूयम् च राघवम् इति पौरस्त्रियो भर्तॄन् दुःखार्तास्तत्तदब्रुवन् युष्माकम् राघवोरण्ये योगक्षेमम् विधास्यति सीता नारी जनस्यास्य योगक्षेमम् करिष्यति कोऽन्वनेन प्रतीतेन सोत्कण्ठितजनेन च सम्प्रीयेता मनोज्ञेन वासेन हृतचेतसा कैकेय्या यद् चेद्राज्यम् स्यादधर्म्यमनाथवत् न हि नो जीवितेनार्थः कुतः पुत्रैः कुतो धनैः यया पुत्रश्च भर्ता च त्यक्ता वैश्वर्यकारणात् कंसा परिहरेदन्यम् कैकेयी कुलपांसनी कैकेय्या न वयम् राज्ये भृतका हि वसेमहि जीवन्त्या जातु जीवन्त्यः पुत्रैरपि शपामहे या पुत्रम् पार्थिवेन्द्रस्य प्रवासयति निर्घृणा कस्ताम् प्राप्य सुखम् जीवेत धर्म्याम् दुष्टचारिणीम् उपद्रुतमिदम् सर्वमनालम्भमनायकम् कैकेय्यास्तु कृते सर्वम् विनाशमुपयास्यति न हि प्रव्रजते रामे जीविष्यति महीपतिः मृते दशरथे व्यक्तम् विलोपस्तदनन्तरम् ते विषम् पिबतालोड्य क्षीणपुण्याः सुदुःखिताः राघवम् वानुगच्छध्वमश्रुतिम् वापि गच्छता मिथ्या प्रव्राजितो रामः सभार्यः सह लक्ष्मणः भरते सन्निबद्धा स्मः सौनिके पशवो यथा पूर्णचन्द्राननश्यामो गूढजत्रुररिन्दमः आजानुबाहुः पद्माक्षो रामो लक्ष्मणपूर्वजः पूर्वाभिभाषी मधुरः सत्यवादी महाबलः सौम्यश्च सर्वलोकस्य चन्द्रवत्प्रियदर्शनः नूनम् पुरुषशार्दूलो मत्तमातङ्गविक्रमः
शोभयिष्यत्यरण्यानि विचरन् स महारथः तास्तथा विलपन्त्यस्तु नगरे नागरस्त्रियः चुक्रुषुर्दुःखसन्तप्ता मृत्योरिव भयागमे इत्येवम् विलपन्तीनाम् स्त्रीणाम् वेश्मसु राघवम् जगामास्तम् दिनकरो रजनी चाभ्यवर्तत नष्टज्वलनसन्तापा प्रशान्ताध्याय सत्कथा तिमिरेणानुलिप्तेव तदा सा नगरी बभौ उपशान्तवनिक्पण्या नष्टहर्षा निराश्रया अयोध्या नगरी चासीन्नष्टतारमिवाम्बरम् तदा स्त्रियो रामनिमित्तमातुरा यथा सुते भ्रातरिवा विवासिते विलप्य दीनारुरुदुर्विचेतसः सुतैर्हिता सामधिकोऽपि सोऽभवत् प्रशान्तगीतोत्सवनृत्यवादना विभ्रष्टहर्षापि हितापणोदया तदा ह्ययोध्या नगरी बभूव सा महार्णवः सङ्क्षपितोदको यथा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 48 सर्गः।